गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। सद्गुरुचरणारविन्दाभ्यां नमः। आतो न इन्द्रक्षुमन्तं चित्रं ग्राभं सङ्गृभाय महाहस्ते दक्षिणेन विद्माहित्वा आतु विकूर्मिन्तु विदेशं तु विमाघं तु विमात्रमवोभिः न हित्वा आशूरदेवानमर्ता आसोदित्सन्तं भीमन्नगां वारयन्ते। एतोन्विन्द्रं स्तवामेषानं वस्वस्वराजं नराधासामर्धिषन्नः प्रस्तोषदुपागासि शक्ष्रवत्सामागीयमानम् अभिराधासा जुगुरत् आनो भरदक्षिणेनाभिसव्येन प्रवेश इन्द्रमानो वसोर्निर्भाक् उपक्रमस्वाभरदृशता धृष्णो जनानाम् अदाशुष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः समित्वः अस्माभिः सुतं सानुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्चमक्षुजारन्ते। निषुसीदगणपते गणेषु त्वामा आहुर्विप्रातमं कवीनां नरिते त्वत्क्रियते किञ्चनारे महामर्कं माघवं चित्रमर्च अभिख्यानो मघवन्नाधामानान् सखे बोधिवासुपते सखीनां रणं कृधिरणकृत्सत्यशुष्मा भक्ते चिदाभाजाराये अस्मान् गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रावस्तमं ज्येष्ठराजं ब्रह्माणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः।